अथ ईशावास्योपनिषद् पञ्चमः मन्त्रः तदेचति तन्नैचति तत्तरे तदवन्तिके तदन्तरस्य सर्वस्य तद् सर्वस्यास्य बाह्यतः आत्मा स्वयं न गच्छति, परन्तु तस्य उपरि जगतः समस्तवस्तूनि गतिशीलानि भवन्ति। भूमिः न गच्छति, परन्तु भूमि उपरि अस्माकं वाहनानि गतिशीलानि भवन्ति। आकाशः गतिशीलः च भवति, परन्तु आकाशे ग्रहनक्षत्राणि गतिशीलानि भवन्ति। समुद्रः न अग्रेसरति, परन्तु तस्य उपरि ऊर्मयः उत्थितः भवन्ति। गतौ शक्तिदाता सम्भवकर्ता भाविन आत्मा गतिशीलः न सन् अपि गतिशीलः प्रतीयते, परन्तु रेलयानस्य गमनसमये वृक्षः स्थिरः भवन्ति, यानं गतिशीलं भवति। एतदर्थं सर्पव्यापकत्वात् तस्य अन्यत् स्थानं किमपि नास्ति, परन्तु आत्मा ब्रह्म वा सर्पव्यापकत्वात् कुत्र वा सः गमिष्यति, सर्वत्र अयं विराजति। स्थानपरिवर्तनम् इति कथनस्य अयमेव अभिप्राय अस्ति। स्थानान्तरं विना गतिः असम्भवा, गतो एकं स्थानं परित्यज्य अन्यत्र गन्तुं पतति। आत्मा ब्रह्म वा सर्वत्र विराजते, सम्पूर्णजगति प्राणिषु च आत्मा विराजते। आत्मनः अस्तित्वं सर्वत्र बहिः अन्तवा विराजते, सत्यता तथैव तिष्ठति। वृक्षदर्शनेन वृक्षस्य अस्तित्वम् अस्माभिः सर्वैः अनुभूयते, तथैव वनं नदी मनुष्यः पशुः वृक्षः लता च इति सर्वेषाम् अस्तित्वं वर्तते। एतत्तु सत्यमेव, अपि च समग्रपार्थिवजगतः अस्तित्वं सत्यमेव। यत्र अस्तित्वं तत्र सत्यता, परस्परं द्वयं परिपूरकम्, तथैव आत्मनः अस्तित्वं सत्यता च वर्तते। अग्निः रुत्तापः आलकाग्निः गुणः नास्ति, उत्तापः आलकः च अग्निः मूलतत्त्वभूतं, मूलम् उपादानम् इव मूलपिण्डं च। प्रत्येक अणुपरमाणुमध्ये इदं तत्त्वद्वयं विराजते, वस्त्रं सूत्रं च अनयः गुणः धवलता एव। सूत्रं वस्त्रस्य गुणः नास्ति, सूत्रं वस्त्रस्य उपादानं, वस्त्रं सूत्रं च एकेन उपादानेन सम्भवति। श्रीरामकृष्णपरमहंस भाषया एकस्य पादकन्दुकस्य निर्माणम् अन्तर्देशबहिर्देश उभयपार्श्वं नीत्वा सञ्जायते, अन्तर्देशबहिर्देशस्य उपादानं न हि पृथक् भवति। तथैव आत्मशक्तिः आध्यात्मिकशक्तिः जगतः अन्तर्देशे बहिर्देशे उभयत्र विराजते। तरङ्गदृष्टिकणात् समुद्रः गर्जति इति कथ्यते, सः समुद्र शुद्धस्वरूपेण गहनं गम्भीरं शान्तम् अचलं च तिष्ठति। आत्मा स्वरूपेण अक्रिया सन् शरीरं मनः बुद्धिदृष्ट्या द्रष्टा विज्ञाता इत्यादिभिः संज्ञाभिः सम्बोध्यते। नावः अग्रे सरति, परन्तु नदी न अग्रे गच्छति, अग्रे सरति वा। रेलस्थानके सुस्थिररेलयाने उपविशन्तः यात्रिणः वातायनेन यदा गतिशीलं रेलयानं पश्यन्ति तदा तेभ्यः प्रतीयते यत् तत्र ते यत्र ते उपविशन्ति तत् यानं चलति। गतिशीलवस्तु
सन्दर्भे अचल वस्तु अपि गतिशीलं प्रतीयते। गतिः सर्वदा सापेक्षिकी। आत्मानम् अपि उपाधीनां क्रियासापेक्षिणः कर्ता भक्ता च कथ्यते, न तु स्वरूपदृष्टिकणात्। तत्त्वतीवदूरम् अतीवसमीपं च सर्वव्यापिनं परमात्मा परमात्मने इयं परिभाषा दातुं पार्यते। सर्वव्यापिने परमात्मने इयं परिभाषा दातुं पार्यते। भारतं केवलं दिल्लीनगरे मुम्बईनगरे वा न तिष्ठति, अपि च कन्याकुमार्यां कलकतायां च वर्तते। अतः तथैव आत्मा न केवलं देशीयः अपि तु सर्वत्र परिव्याप्तः एव। आत्मानं केवलं हृदि संस्थितम् इति ज्ञानं यथेष्टं न भवति, परन्तु तत्तु सर्वत्र व्याप्तम् इति अनुभूयते। यत् आत्मतत्त्वम् अत्र तत्र सर्वत्र अस्ति, तदेव तत्रापि अस्ति, सर्वत्र च तिष्ठति। उपरक्तविचारं विस्तीर्य कथयितुं पार्यते यत् आत्मा सर्वेषां बहिर्देशे अन्तर्देशे अपि तिष्ठति। आत्मा साधकस्य व्यक्तित्वस्य मूलतत्त्वम् एव। अस्य सम्पूर्णदृश्यमानस्य जगतः अधिष्ठानम्। आत्मानं हृदि संस्थितम् इति विज्ञाय पूर्णतमनः अन्तर्मुखीकरणस्य अर्थ सत्यस्य निषेधः। यत्तु हिन्दुदर्शनकरणात् निन्द्यः। योजनः ये जनः हिन्दूनां धर्मग्रन्थेन तत्त्वतः जानन्ति, ते हिन्दुधर्मस्य उपरि अन्तर्मुखी करणस्य आरोपं कुर्वन्ति स्म। वास्तवतः उपनिषत् प्रकृतहिन्दुत्वम् आह्वयति। व्यक्तिनिष्ठताम् अन्तर्मुखितां नीत्वा स्वयं मुक्तः स्यात्। समाजः राष्ट्रं बाह्य जगति घटिताः घटनाः प्रति उदासीनता न आनेतव्या। एतत्तु न प्रकृतजीवनम्। अनेन वेदव्यास भगवन्तं श्रीकृष्णं तस्य जीवनकाले अस्माकं समीपे आदर्शरूपेण प्रस्तुत्य समीचीनं न कृतम् इति कथयितुं पार्यते, परन्तु एतत् तु न सत्यम्। भगवान् श्रीकृष्ण स्वस्य जीवनकाले सर्वं व्यक्तिगतं पारिवारिकं सामाजिकं राष्ट्रीयसमस्याः सफलतापूर्वकं समाधानं कृतं। जीवने सः कदापि पलायनं न कृतं, न च किमपि वस्तु प्राप्त्यर्थं कामनां कृतवान् एव। यदा यादृशी स्थितिः वा आगच्छेत् तत्र तस्मिन् समये स्वस्य उत्तरदायित्वं विज्ञाय पूर्णनिष्ठया परिश्रम्य अतीव गम्भीरां विपदपूर्णाम् अराजकतापूर्णां परिस्थितिम् अपि चिरस्थायी सफलतायां परिवर्तयति अयं भगवान् श्रीकृष्णः। ॐ पूर्णमदः पूर्णमिदम् पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः।